ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಶಿವಯೋಗದ ನಾಗರ ಪಂಚಮಿಯ ಈ ದಿನ ನಾವು ಒಂದು ಅದ್ಭುತ ಹಾಗೂ ತುಂಬಾ ಜನರಿಗೆ ಫಲ ಕೊಟ್ಟಿರುವ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರದ ಹೆಸರು ನವನಾಗ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪ್ರಾತಃ ಕಾಲದಲ್ಲಿ ಹಾಗೂ ಸಾಯಂಕಾಲದಲ್ಲಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಎಲ್ಲ ರೀತಿಯ ನಾಗದೋಷಗಳು ಪರಿಹಾರವಾಗುತ್ತವೆ ವಿಷಭಯ ದೂರವಾಗುತ್ತದೆ ಎಲ್ಲಾ ಕಾರ್ಯದಲ್ಲೂ ಗೆಲುವು ದೊರೆಯುತ್ತದೆ ಸುಖ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಅಪಾರ ಧನ ಲಾಭವಾಗುತ್ತದೆ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ಜ್ವರ ಬಂದಾಗ ನಿಶಕ್ತಿಯಾಗುತ್ತದೆ ಆಗ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ಅಮೃತ ಬಳ್ಳಿ ಹಾಗೂ ಶುಂಠಿ ಹಾಕಿ ಕಷಾಯವನ್ನು ತಯಾರಿಸಿಕೊಳ್ಳಿ ಈ ಕಷಾಯಕ್ಕೆ ಸ್ವಲ್ಪ ಕಲ್ಲು ಸಕ್ಕರೆಯನ್ನು ಹಾಕಿ ಕಲ್ಲು ಸಕ್ಕರೆ ಕರಗಿದ ನಂತರ ಈ ಕಷಾಯವನ್ನು ಸೇವಿಸಿ ಹೀಗೆ ಹದಿನೈದು ದಿನಗಳವರೆಗೆ ಮಾಡಿ ಹೀಗೆ ಮಾಡುವುದರಿಂದ ನಿಶಕ್ತಿ ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ರೋಗ ನಿರೋಧಕ ಶಕ್ತಿಯು ವೃದ್ಧಿಯಾಗುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ मन्त्रश्रवणमाडम् नवनागदेवाय न महा कमेण्ट् मािबन्धुळे मन्त्रपारायणवनु शुरुमाडोण अनन्तं वासु किं शेषम् पद्मनाभं च कम्बलम् शङ्खपालम् तक्षकं तक्षकम् काळियम् तथा अनन्तं वासु किं शेषं पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकम् तथा अनन्तं वासु किं शेषं पद्मनाभं च कम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकम् काळियम् तथा अनन्तम् वासु किं शेषम् पद्मनाभं शङ्खपालं शङ्खपालम् धृतराष्ट्रम् तक्षकम् तथा अनन्तं वासुकिं शेषं शेषम् पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रम् तक्षकम् काळियम् तथा अनन्तम् वासु किं शेषम् पद्मनाभं चकम्बलम् शङ्खपालम् धृतराष्ट्रम् तक्षकम् काळियम् तथा अनन्तम् वासु किं शेषम् पद्मनाभम् चकम्बलम् शङ्खपालम् धृतराष्ट्रम् तक्षकम् काळियम् तथा

अनन्तं वासु किं शेषम् पद्मनाभं चकम्बलम् शङ्खपालम् धृतराष्ट्रं तक्षकम् तथा वासु शेषम् शङ्खपालम् तक्षकम् तथा अनन्तं वासुकिं शेषं पद्मनाभं पद्मनाभं चकम्बलम् शङ्खपालम् धृतराष्ट्रं तक्षकम् तथा अनन्तं वासुकिं शेषं शेषम् पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकं काळियम् तथा अनन्तं वासु किं शेषम् पद्मनाभं चकम् बलम् शङ्खपालम् धृतराष्ट्रं तक्षकथा अनन्तं वासु किं शेषम् पद्मनाभं चकम्बलम् शङ्खपालम् धृतराष्ट्रं तक्षकम् काळियम् तथा अनन्तं वासु किं शेषम् पद्मनाभं चकम्बलम् शङ्खपालम् धृतराष्ट्रं तक्षकम् तथा अनन्तं वासु किं शेषम् पद्मनाभं चकम्बलम् शङ्खपालम् धृतराष्ट्रं तक्षकम् काळियम् तथा अनन्तं वासुकिं शेषं पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकम् तथा अनन्तं धृतराष्ट्रं तथा अनन्तं वासु किं शेषं पद्मनाभं चकं बलं शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा अनन्तं वासु किं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा अनन्तं वासु किं शेषं पद्मनाभं चकम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा अनन्तं वासु किं शेषं पद्मनाभं च कम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा अनन्तं वासुकिं शेषं पद्मनाभं चकम् शङ्खपालम् धृतराष्ट्रं तथा अनन्तं वासुकिं शेषं शेषम् पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकं काळियम् तथा अनन्तं वासु किं शेषम् पद्मनाभं शङ्खपालं शङ्खपालम् धृतराष्ट्रम् तक्षकम् तथा अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलम् शङ्खपालम् धृतराष्ट्रम् तक्षकम् काळियम् तथा अनन्तं वासु किं शेषं पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकं काळियम् तथा अनन्तं वासु किं शेषं पद्मनाभं च कम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकम् काळियं तथा ु किं शेषं पद्मनाभं चकम् धृतराष्ट्रं तथा अनन्तं वासु शेषं पद्मनाभं चकलं शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा अनन्तं वासुकिं शेषं पद्मनाभं शङ्खपालं चकम्बलम् तक्षकं धृतराष्ट्रम् तथा अनन्तं वासुकिं शेषं शेषम् पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकं काळियम् तथा अनन्तं वासु किं शेषं पद्मनाभं चकं बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा अनन्तं वासु किं शेषं पद्मनाभं च कं बलं शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा अनन्तं वासु किं शेषं पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकम् तथा अनन्तं वासु किं शेषं पद्मनाभं च कम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकम् काळियम् तथा अनन्तं वासु किं शेषम् पद्मनाभं चकम्बलम् शङ्खपालम् धृतराष्ट्रं तक्षकम् तथा अनन्तं वासु किं शेषम् पद्मनाभं चकम्बलम् शङ्खपालम् धृतराष्ट्रं तक्षकम् काळियम् तथा अनन्तं वासु किं शेषम् पद्मनाभं चकम्बलम् शङ्खपालम् धृतराष्ट्रम् तक्षकम् तथा अनन्तं वासु किं शेषम् पद्मनाभं चकम्बलम् शङ्खपालम् धृतराष्ट्रम् तक्षकम् काळियम् तथा अनन्तं वासु किं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा अनन्तं वासु किं शेषं पद्मनाभं च कम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा अनन्तं वासु किं शेषम् पद्मनाभं चकम्बलम् शङ्खपालम् धृतराष्ट्रं तक्षकम् तथा अनन्तं वासु किं शेषम् पद्मनाभं चकम्बलम् शङ्खपालम् धृतराष्ट्रं तक्षकम् काळियम् तथा अनन्तं वासुकिं शेषं शेषम् पद्मनाभं चकम् शङ्खपालं शङ्खपालम् तक्षकं तक्षकम् तथा अनन्तं वासुकिं शेषं शेषम् पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रम् तक्षकं काळियम् तथा अनन्तं वासु किं शेषं पद्मनाभं चकं बलं शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा अनन्तं वासु किं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा

अनन्तं वासुकिं शेषं पद्मनाभं शङ्खपालं चकम्बलम् तक्षकं धृतराष्ट्रम् तथा अनन्तं वासुकिं शेषं शेषम् पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकं काळियम् तथा अनन्तं वासुकिं शेषं पद्मनाभं चकं शङ्खपालं धृतराष्ट्रं तक्षकं अनन्तं शेषं पद्मनाभं च शङ्खपालं धृतराष्ट्रं तथा किं शेषम् पद्मनाभं चकम् बलम् शङ्खपालम् धृतराष्ट्रं तक्षकम् तथा अनन्तं वासु किं शेषम् पद्मनाभं च कम्बलम् शङ्खपालम् धृतराष्ट्रं तक्षकम् काळियम् तथा

अनन्तं वासुकिं शेषं पद्मनाभं शङ्खपालं चकम्बलम् तक्षकं धृतराष्ट्रम् तथा अनन्तं वासुकिं शेषं शेषम् पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकं काळियम् तथा

अनन्तं वासु किं शेषं पद्मनाभं चकम्बलम् शङ्खपालम् धृतराष्ट्रं तक्षकम् तथा अनन्तं वासु किं शेषम् पद्मनाभं चकलम् शङ्खपालं धृतराष्ट्रं तक्षकम् काळियम् तथा अनन्तं वासुकिं शेषं पद्मनाभं चकम् शङ्खपालम् धृतराष्ट्रं तथा अनन्तं वासुकिं शेषं शेषम् पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकं काळियम् तथा अनन्तं वासु किं शेषं पद्मनाभं चकलं शङ्खपालं धृतराष्ट्रं तक्षकं काळियम् तथा अनन्तं वासु किं शेषं पद्मनाभं च कम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा अनन्तं वासु किं शेषं पद्मनाभं चकं बलं शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा अनन्तं वासु किं शेषं पद्मनाभं च कम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा अनन्तं वासुकिं शेषं तथा अनन्तं वासुकिं शेषं पद्मनाभं चकबलम् शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा अनन्तं वासुकिं शेषं शेषम् पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रम् तक्षकं कालियम् तथा अनन्तं वासुकिं शेषं शेषम् पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रम् तक्षकं काळियम् तथा अनन्तं वासु किं शेषं पद्मनाभं चकं बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा अनन्तं वासु किं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा अनन्तं वासु किं शेषं पद्मनाभं चकम्बलम् शङ्खपालम् धृतराष्ट्रं तक्षकम् तथा अनन्तं वासु किं शेषम् पद्मनाभं चकलम् शङ्खपालम् धृतराष्ट्रं तक्षकम् काळियम् तथा

ं शेषम् पद्मनाभं चकम् शङ्खपालम् धृतराष्ट्रम् तथा अनन्तं वासु किं शेषम् पद्मनाभं चकम्बलम् शङ्खपालम् धृतराष्ट्रम् तक्षकम् काळियम् तथा अनन्तं वासु किं शेषं पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकम् तथा अनन्तं वासु किं शेषम् पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकम् काळियम् तथा

अनन्तम् वासु शेषम् पद्मनाभं चकम् बलम् शङ्खपालम् धृतराष्ट्रम् तक्षकम् तथा अनन्तम् शङ्खपालम् धृतराष्ट्रम् तक्षकम् तथा अनन्तं वासु किं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा अनन्तं वासु किं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा अनन्तं वासुकिं शेषं पद्मनाभं चलम् धृतराष्ट्रं तथा अनन्तं वासुकिं शेषं पद्मनाभं चकलम् शङ्खपालं धृतराष्ट्रं तक्षकम् काळियम् तथा अनन्तं वासुकिं शेषं शेषम् पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रम् तक्षकं कालियम् तथा अनन्तं वासुकिं शेषं शेषम् पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रम् तक्षकं काळियम् तथा अनन्तम् वासु किं शेषम् पद्मनाभं चकम्बलम् शङ्खपालम् धृतराष्ट्रम् तक्षकम् काळियम् तथा अनन्तम् वासु किं शेषम् पद्मनाभं च कम्बलम् शङ्खपालम् धृतराष्ट्रम् तक्षकम् काळियम् तथा

अनन्तं वासुकिं शेषं पद्मनाभं चकम्बलम् शङ्खपालम् धृतराष्ट्रं तक्षकम् तथा अनन्तं वासुकिं शेषं शेषम् पद्मनाभं चकम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकं काळियम् तथा अनन्तं वासु किं शेषम् पद्मनाभं शङ्खपालं शङ्खपालम् तक्षकं तक्षकम् तथा अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलम् शङ्खपालम् धृतराष्ट्रं तक्षकम् काळियम् तथा अनन्तं वासु किं शेषं पद्मनाभं चकं बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा अनन्तं वासु किं शेषं पद्मनाभं च कं बलं शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा

अनन्तम् वासुकिं शेषं पद्मनाभं पद्मनाभम् च कम्बलम् शङ्खपालम् धृतराष्ट्रम् तथा